ओम गणेशाय नमः। आज आप उच्चिष्ट गणपति कवच का श्रवण करने जा रहे हैं। इस कवच के श्रवण से कर्जों से मुक्ति मिलती है और दरिद्रता दूर होती है। आर्थिक और व्यापारिक तरक्की होती है, लक्ष्मी की प्राप्ति होती है और उसका पूरा लाभ मिलता है। भगवान गणपति की कृपा प्राप्त होती है। हर तरह की नकारात्मक शक्ति का नाश होता है। रोग, दोष, प्रेत, तंत्र, शत्रु से छुटकारा मिलता है। हर बुरी शक्ति और शत्रु से सुरक्षा होती है। आज हमने इस कवच के 3 पाठ श्रवण के लिए उपलब्ध कराए हैं। लगातार श्रवण करें, हर तरह का संकट, विघ्न, कष्ट समाप्त होगा। सुनते रहिए गणेश कवच। ओम उच्छिष्ट गणेश कवचम अथ श्री उच्छिष्ट गणेश कवचम प्रारंभ। देव्युवाच ओम देव देव जगन्नाथ सृष्टि स्थित लयात्मक बिना ध्यानं बिना मंत्रं बिना होमं बिना जपं येन स्मरण मात्रेण लभ्यते चासु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि गुह्याद्गुह्यतरं महत उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जने रण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यग् जपं चरेत्। स्नान शौचादिकं नास्ति निर्बधनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्र शपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय फलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वराघ्नाय ब्रह्माणि गमनाय च अशक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं कदाचन गुरुभक्ताय दातव्यं सशिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण ह्यन्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजाप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते अथ वक्ष्यामि देवेशी कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलप्रदम् ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यम् उच्छिष्टगणदेवता हृदये पातु मां नित्यम्
उच्छिष्टगणदेवता गुह्येयो रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतीश्वरः परः पातु आस्यां जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गबीजं च तथा रक्षे तथा त्वग्रे च पृष्ठके सर्वकामश्च पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं तथा कट्यां द्वावुरुसिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तम् उच्छिष्टगणनायकः अपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथा काशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकाराग्रहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतं त्रैलोक्ये सततं पातु दुभुजश्च चतुर्भुजः बाह्यमभ्यन्तरं पातु सिद्धिबुद्धिरविनायकः सर्वसिद्धिप्रदं देवी कवचवृद्धिसिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचं मुच्छिष्टगणनायकं सर्ववरमसुदेवेशि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्रः सदा पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु मां च धनेश्वरः गदाधरः सदा पातु मां काममोहितः नग्ननारीरतः पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्ति
शक्तियुक्तिः सदावतु बालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथं च मदाघूर्णितलोचनः नारीयोनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु मां भक्तवल्लभः जटाधरः सदा पातु मां च किरीटिकः पद्मासनस्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरी युक्तः पातु मां मन्मथः प्रभुः क्षेत्रपः पिशितं पातु मां श्रुतिपाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः अस्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः क्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रबालकगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाश्चिन्तितप्रदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदैवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुरवक्त्रः षडाननगणेश्वरः मयूरवाहनः पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां रसिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातलस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनं राजद्वारस्थितं पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णु शिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथस्य समन्त्रं कवचं परम् स्मरणात् भूपतित्वं च लभते शाङ्गतां ध्रुवम् वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणं प्रातरमध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्या दिवसे रात्रौ पूजने मानदायकं सर्वसौभाग्यदं शीघ्रं दारे
दारिद्र्यार्णवघातकम् सुदार सुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जलेऽथवा दलेरण्ये सिन्धुतीरे सरित्तटे शंसाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवं सागरे च महासीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षसजे भये राक्षसी यक्षिणी क्रूरा शाकनी डाकनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवा अनन्तफलदं देवी सतिमोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेत् गणनायकम् इह जन्मानि पापिष्ठो जन्मान्ते मूषको भवेत् इति परमहंसं देवदेवार्चनं च कवच परमदिव्यं पार्वतीपुत्ररूपं पठति परमभोगैश्वर्यमोक्षप्रदं च लभति सकलसौख्यं शक्तिपुत्रप्रसादात् अथवा इति परमो रहस्यं देवदेवार्चितस्य कवचमुदितमेतत् पार्वतीशेन देव्यै पठति च लभ्यते वै भक्तितो भक्तवर्यः प्रचुर सकलसौख्यं शक्तिपुत्रप्रसादा इति श्री रुद्रयामल तन्त्रे उमामहेश्वर संवादे श्रीमद्दुष्टिष्टगणेशकवचं सम्पूर्णम् ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः देवदेव जगन्नाथ सृष्टि स्थितलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चासु चिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो ईश्वर उवाच शृणु देवी प्रवक्ष्यामि गुह्याद्गुह्यतरं महत उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जनेरण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यग् जपं चरेत् स्नानशौचादिकं नास्ति निर्बधनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्र शपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय खलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वराघ्नाय ब्रह्माणि गमनाय च
अशक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं न दातव्यं न दातव्यं कदाचन गुरुभक्ताय दातव्यं सशिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण ह्यन्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदं देहोच्छिष्टैः प्रजाप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते अथ वक्ष्यामि देवेशि कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलप्रदं ऋषिरमे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यम् उच्छिष्टगणदेवता हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकं हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतीश्वरः परः पातु आस्यां जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गबीजं च तथा रक्षे तथा त्वग्रे च पृष्ठके सर्वकामश्च हृत्पातु पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं तथा कट्यां द्वावुरुसिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तम् उच्छिष्टगणनायकः अपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथा काशे पाताले विदिशाष्टके अहर्निशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकाराग्रहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम वक्त्राद्विनिर्गतं त्रैलोक्ये सततं पातु दुभुजश्च चतुर्भुजः बाह्यमभ्यन्तरं पातु सिद्धिबुद्धिरविनायकः सर्वसिद्धिप्रदं देवी कवचवृद्धिसिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचं मुच्छिष्टगणनायकं सर्ववरमसुदेवेशि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्र
मित्रः सदा पातु पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्धुरार्चितः पञ्चमोदकरः पातु पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु पातु मां च धनेश्वरः गदाधरः सदा पातु पातु मां काममोहितः नग्ननारीरतः पातु पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु बालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथं च मदाघूर्णितलोचनः नारीयोनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु पातु मां भक्तवल्लभः जटाधरः सदा पातु पातु मां च किरीटिकः पद्मासनस्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरी युक्तः पातु मां मन्मथः प्रभुः क्षेत्रपः पिशितं पातु पातु मां श्रुतिपाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः अस्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः सुलक्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रा गणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रबालकगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्ष गणनायकः दिव्यौषधिसमुद्भूतो गणेशश्चिन्तितप्रदः लवणस्य गणाध्यक्षो मृत्तिका गणनायकः तण्डुलाक्ष गणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्ष गणाध्यक्षो रुद्राक्ष गणदैवतः नवरत्न गणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुर्वक्त्रः षडानन गणेश्वरः मयूरवाहनः पातु पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां रसिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातलस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनं राजद्वारस्थितं पातु पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णु शिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथस्य मन्त्रं कवचं परम् स्मरणात् भूपतित्वं च लभते शाङ्गतां ध्रुवम् वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणं
प्रातरमध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्या दिवसे रात्रौ पूजने मानदायकम् सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकम् सुदारसुप्रजा सौख्यं सर्वसिद्धिकरं नृणां जलेऽथवादले रण्ये सिन्धुतीरे सरित्तटे शंसाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवं सागरे च महाशीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षसजे भये राक्षसी यक्षणी क्रूरा शाकनी डाकनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवा अनन्तफलदं देवी सति मोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेत् गणनायकम् इह जन्मानि पापिष्ठो जन्मान्ते मूषको भवेत् इति परमहंसं देवदेवार्चनं च कवच परमदिव्यं पार्वतीपुत्ररूपं पठति परमभोगैश्वर्यमोक्षप्रदं च लभति सकलसौख्यं शक्तिपुत्रप्रसादात् अथवा इति परम रहस्यं देवदेवार्चितस्य कवचमुदितमेतत् पार्वतीशेन देव्यै पठति च लभ्यते वै भक्तितो भक्तवर्यः प्रचुरसकलसौख्यं शक्तिपुत्रप्रसादात् इति श्री रुद्रयामलतन्त्रे उमामहेश्वर संवादे श्रीमद्दुष्टिष्टगणेशकवचं सम्पूर्णम्। ॐ गङ्गणपतये नमः। ॐ गङ्गणपतये नमः। ॐ गङ्गणपतये नमः। देवदेव जगन्नाथ सृष्टि स्थितलयात्मक विना ध्यानं विना मन्त्रं विना होमं विना जपं येन स्मरणमात्रेण लभ्यते चासुचिन्तितं तदेव श्रोतुमिच्छामि कथयस्व जगत्प्रभो। ईश्वर उवाच शृणु देवी प्रवक्ष्यामि गुह्याद्गुह्यतरं महत उच्छिष्टगणनाथस्य कवचं सर्वसिद्धिदम् अल्पायासैर्विना कष्टैर्जपमात्रेण सिद्धिदम् एकान्ते निर्जने रण्ये गह्वरे चरणाङ्गणे सिन्धुतीरे च गङ्गायाः कूले वृक्षतले जले सर्वदेवालये तीर्थे लब्ध्वा सम्यग् जपं चरेत् स्नान शौचादिकं नास्ति निर्बधनं प्रिये दारिद्र्यान्तकरं शीघ्रं सर्वतत्त्वं जनप्रिये सहस्र शपथं कृत्वा यदि स्नेहोऽस्ति मां प्रति निन्दकाय कुशिष्याय फलाय कुटिलाय च दुष्टाय परशिष्याय घातकाय शठाय च वञ्चकाय वराघ्नाय ब्रह्माणि गमनाय च
अशक्ताय च क्रूराय गुरुद्रोहरताय च न दातव्यं न दातव्यं न दातव्यं कदाचन गुरुभक्ताय दातव्यं सशिष्याय विशेषतः तेषां सिद्ध्यन्ति शीघ्रेण ह्यन्यथा न च सिद्ध्यति गुरुसन्तुष्टिमात्रेण कलौ प्रत्यक्षसिद्धिदम् देहोच्छिष्टैः प्रजप्तव्यं तथोच्छिष्टैर्महामनुः आकाशे च फलं प्राप्तं नान्यथा वचनं मम एषा राजवती विद्या विना पुण्यं न लभ्यते अथ वक्ष्यामि देवेशी कवचं मन्त्रपूर्वकं येन विज्ञातमात्रेण राजभोगफलप्रदम् ऋषिर्मे गणकः पातु शिरसि च निरन्तरं त्राहि मां देवि गायत्री छन्दो ऋषिः सदा मुखे हृदये पातु मां नित्यम् उच्छिष्टगणदेवता हृदये पातु मां नित्यमुच्छिष्टगणदेवता गुह्ये रक्षतु तद्बीजं स्वाहा शक्तिश्च पादयोः कामकीलक सर्वाङ्गे विनियोगश्च सर्वदा पार्श्वद्वये सदा पातु स्वशक्तिं गणनायकः शिखायां पातु तद्बीजं भ्रूमध्ये तारबीजकम् हस्तिवक्त्रश्च शिरसि लम्बोदरो ललाटके उच्छिष्टो नेत्रयोः पातु कर्णौ पातु महात्मने पाशाङ्कुशमहाबीजं नासिकायां च रक्षतु भूतीश्वरः परः पातु आस्यां जिह्वां स्वयं वपुः तद्बीजं पातु मां नित्यं ग्रीवायां कण्ठदेशके गबीजं च तथा रक्षे तथा त्वग्रे च पृष्ठके सर्वकामश्च हृत्पातु पातु मां च करद्वये उच्छिष्टाय च हृदये वह्निबीजं तथोदरे मायाबीजं तथा कट्यां द्वावुरुसिद्धिदायकः जङ्घायां गणनाथश्च पादौ पातु विनायकः शिरसः पादपर्यन्तम् उच्छिष्टगणनायकः अपादमस्तकान्तं च उमापुत्रश्च पातु मां दिशोष्टौ च तथा काशे पाताले विदिशाष्टके आहरनिशं च मां पातु मदचञ्चललोचनः जले नले च संग्रामे दुष्टकाराग्रहे वने राजद्वारे घोरपथे पातु मां गणनायकः इदं तु कवचं गुह्यं मम भक्त
वक्त्राद् विनिर्गतं त्रैलोक्ये सततं पातु दुभुजश्च चतुर्भुजः बाह्यमभ्यन्तरं पातु सिद्धिबुद्धिरविनायकः सर्वसिद्धिप्रदं देवी कवचवृद्धिसिद्धिदम् एकान्ते प्रजपेन्मन्त्रं कवचं युक्तिसंयुतम् इदं रहस्यं कवचं मुच्छिष्टगणनायकं सर्ववरमसुदेवेशि इदं कवचनायकम् एतत् कवचमाहात्म्यं वर्णितं नैव शक्यते धर्मार्थकाममोक्षं च नानाफलप्रदं नृणां शिवपुत्रः सदा पातु पातु मां सुरार्चितः गजाननः सदा पातु गणराजश्च पातु मां सदा शक्तिरतः पातु पातु मां कामविह्वलः सर्वाभरणभूषाढ्यः पातु मां सिन्दूरार्चितः पञ्चमोदकरः पातु पातु मां पार्वतीसुतः पाशाङ्कुशधरः पातु पातु मां च धनेश्वरः गदाधरः सदा पातु पातु मां काममोहितः नग्ननारीरतः पातु पातु मां च गणेश्वरः अक्षयं वरदः पातु शक्तियुक्तिः सदावतु बालचन्द्रः सदा पातु नानारत्नविभूषितः उच्छिष्टगणनाथं च मदाघूर्णितलोचनः नारीयोनिरसास्वादः पातु मां गजकर्णकः प्रसन्नवदनः पातु पातु मां भक्तवल्लभः जटाधरः सदा पातु पातु मां च किरीटिकः पद्मासनस्थितः पातु रक्तवर्णश्च पातु मां नग्नसाममदोन्मत्तः पातु मां गणदैवतः वामाङ्गे सुन्दरी युक्तः पातु मां मन्मथः प्रभुः क्षेत्रपः पिशितं पातु पातु मां श्रुतिपाठकः भूषणाढ्यस्तु मां पातु नानाभोगसमन्वितः अस्मिताननः सदा पातु श्रीगणेशकुलान्वितः श्रीरक्तचन्दनमयः क्षणगणेश्वरः श्वेतार्कगणनाथश्च हरिद्रागणनायकः पारभद्रगणेशश्च पातु सप्तगणेश्वरः प्रबालकगणाध्यक्षो गजदन्तो गणेश्वरः हरबीजगणेशश्च भद्राक्षगणनायकः दिव्यौषधिसमुद्भूतो गणेशाश्चिन्तितप्रदः लवणस्य गणाध्यक्षो मृत्तिकागणनायकः तण्डुलाक्षगणाध्यक्षो गोमयश्च गणेश्वरः स्फटिकाक्षगणाध्यक्षो रुद्राक्षगणदैवतः नवरत्नगणेशश्च आदिदेवो गणेश्वरः पञ्चाननश्चतुर्वक्त्रः षडाननगणेश्वरः
गणेश्वरः मयूरवाहनः पातु पातु मां मूषकासनः पातु मां देवदेवेशः पातु मां रसिपूजितः पातु मां सर्वदा देवो देवदानवपूजितः त्रैलोक्यपूजितो देवः पातु मां च विभुः प्रभुः रङ्गस्थं च सदा पातु सागरस्थं सदावतु भूमिस्थं च सदा पातु पातलस्थं च पातु माम् अन्तरिक्षे सदा पातु आकाशस्थं सदावतु चतुष्पथे सदा पातु त्रिपथस्थं च पातु माम् बिल्वस्थं च वनस्थं च पातु मां सर्वतस्तनं राजद्वारस्थितं पातु पातु मां शीघ्रसिद्धिदः भवानी पूजितः पातु ब्रह्मा विष्णु शिवार्चितः इदं तु कवचं देवी पठनात् सर्वसिद्धिदम् उच्छिष्टगणनाथस्य समन्त्रं कवचं परम् स्मरणात् भूपतित्वं च लभते शाङ्गतां ध्रुवम् वाचः सिद्धिकरं शीघ्रं परसैन्यविदारणं प्रातरमध्याह्नसायाह्ने दिवारात्रौ पठेन्नरः चतुर्थ्या दिवसे रात्रौ पूजने मानदायकं सर्वसौभाग्यदं शीघ्रं दारिद्र्यार्णवघातकं सुदारसुप्रजासौख्यं सर्वसिद्धिकरं नृणां जलेऽथवा दलेरण्ये सिन्धुतीरे सरित्तटे शंसाने दूरदेशे च रणे पर्वतगह्वरे राजद्वारे भये घोरे निर्भयो जायते ध्रुवं सागरे च महासीते दुर्भिक्षे दुष्टसङ्कटे भूतप्रेतपिशाचादि यक्षराक्षसजे भये राक्षसी यक्षणी क्रूरा शाकनी डाकनी गणाः राजमृत्युहरं देवी कवचं कामधेनुवा अनन्तफलदं देवी सतिमोक्षं च पार्वती कवचेन विना मन्त्रं यो जपेत् गणनायकम् इह जन्मानि पापिष्ठो जन्मान्ते मूषको भवेत् इति परमहंसं देवदेवार्चनं च कवच परमदिव्यं पार्वतीपुत्ररूपं पठति परमभोगैश्वर्यमोक्षप्रदं च लभति सकलसौख्यं शक्तिपुत्रप्रसादात् अथवा इति परमो रहस्यं देवदेवार्चितस्य कवचमुदितमेतत् पार्वतीशेन देव्यै पठति च लभ्यते वै भक्तितो भक्तवर्यः प्रचुर सकलसौख्यं शक्तिपुत्रप्रसादा इति श्री रुद्रयामलतन्त्रे उमामहेश्वर संवादे श्रीमद्दुष्टिष्टगणेशकवचं सम्पूर्णम् ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः।